Namaste. Today I am going to teach you lesson 3 उपकारकाः वृक्षाः। वृक्षाः अस्माकं जीवने अति महत्वपूर्णाः भवन्ति। वृक्षेभ्यः वयं न केवलं भोजनं प्राप्नुमः अपि तु अन्यानि बहूनि वस्तूनि प्राप्नुमः येन वयं जीवनं जेतुं सक्षमाः स्मः। वृक्षं विना कुतो जीवनं? Now first I read. You will listen attentively and move your finger on words according to my reading so that you can read properly. Reading is the first stage of learning. Therefore, you must be able to read properly. Now, let us start. वृक्षा अस्माकं जीवनस्य आधाराः सन्ति। एते भूमेः उद्भवन्ति। एतेषां मूलानि पृथिव्यां दूरं दूरं ततानि भवन्ति। मूलानाम् उपरिष्टात् वृक्षस्य प्रकाण्डः भवति। प्रकाण्डात् शाखाः उद्भवन्ति। शाखाभ्यः प्रशाखाः सम्भवन्ति। एतासु प्रशाखासु एव पत्राणि पुष्पाणि फलानि च भवन्ति। वृक्षाः अपि अस्माकम् इव भुक्त्वा पीत्वा च जीवन्ति। मूलानि वृक्षाणां पादाः भवन्ति। एते पादैः पिबन्ति, अतएव पादपाः कथ्यन्ते। मूलानि भूमेः रसं गृहीत्वा अन्येभ्यः अवयवेभ्यः यच्छन्ति, येन एते वृक्षाः फलन्ति। वृक्षाः अपि मनुष्याः इव सुखानि दुःखानि च अनुभवन्ति। एतेषु अपि प्राणाः भवन्ति, अतएव एते प्राणिनः इव जायन्ते वर्धन्ते म्रियन्ते च। परन्तु एते अचराः सन्ति, अर्थात एते खग मृग जलचर नराः इव न चरन्ति। नौ वर्ड मीनिंग एंड भाषिक कार्यम। वृक्षाः अस्माकं जीवनस्य आधाराः सन्ति। वृक्षाः अस्मिन् वाक्ये कतिपदं किम् अस्ति? वृक्षाः। क्रियापदं किम् अस्ति? सन्ति। वृक्षाः इति पदे का विभक्ति? पंचमी विभक्ति प्रथमा विभक्ति एकवचनं। बालकः बालको बालकाः। अस्माकं षष्ठी विभक्ति बहुवचनं, हमारे आवर। जीवनस्य षष्ठी विभक्ति बहुवचनं, जीवन का। आधारः विशेषणं, वृक्षाः बहुवचनं, अतः आधारः अपि बहुवचनं। सन्ति क्रियापदम्। एते भूमेः उद्भवन्ति। एते वृक्षाः। भूमेः पंचमी विभक्ति एकवचने। भूमेः, भूमि शब्दस्य पंचमी विभक्ति एकवचने भूमेः, षष्ठी विभक्ति एकवचने भूमेः। अत्र पंचमी विभक्ति एकवचनं। भूमि से उद्भवन्ति। अस्मिन् वाक्ये कर्तृपदं किम् अस्ति? अस्मिन् वाक्ये कर्तृपदम् एते। क्रियापदं किम्? उद्भवन्ति। भूमे इति पदे का विभक्ति? पंचमी। एतेषां मूलानि पृथिव्यां दूरं दूरं ततानि भवन्ति। एतेषां वृक्षाणाम्, एतेषां प्रणव दैट स्टैंड फॉर नाउन, वृक्षाणां। मूलानि फलं फले फलानि जड़ें। पृथिव्यां, पृथ्वी शब्दस्य सप्तमी विभक्ति एकवचने पृथिव्यां। दूरं दूरं ततानि, तत् शब्दस्य कत् प्रत्यय युक्त शब्द ततः। ततानि फलं गतः गते, गतं गते गतानि, ततं तते ततानि। त प्रत्यय ततानि फैले हुए, स्प्रेड, भवन्ति। पठति पठतः पठन्ति। मूलानां बालकानां षष्ठी विभक्ति बहुवचनं। उपरिष्टात् बालकात् पंचमी विभक्ति एकवचनं। वृक्षस्य बालकस्य षष्ठी विभक्ति एकवचनं। वृक्षिका। प्रकाण्डः प्रथमा विभक्ति एकवचनं। बालकः। तना भवति। अस्मिन् वाक्ये क्रियापदं किम् अस्ति? भवति। अस्मिन् वाक्ये कर्तृपदं किम् अस्ति? प्रकाण्डः। क्रियापद का, कर्तृपद का मतलब ये नहीं होता कि पहला शब्द कर्तृपद होगा। जैसे जिसमें प्रकाण्डः है शुरू में नहीं है, लेकिन कर्तृपद प्रकाण्डः है। कर्तृपद में जो काम करे, जो डोमिनेंट वर्ड है, वही कर्तृपद है। प्रकाण्डात् शाखा उद्भवन्ति। प्रकाण्डात् बालकात्, तना से शाखा ब्रांचेज उद्भवन्ति, निकलते हैं, कमौ। शाखाभ्यः, शाखाओं से पंचमी षष्ठी चतुर्थी पंचमी बहुवचने शाखाभ्यः लताभ्यः। शाखाओं से प्रशाखा, लता लती लता शाख प्रशाखा संभवन्ति उद्भवन्ति। तो शाखाभ्यः कः संभवन्ति? तो प्रशाखा संभवन्ति। कस्याः प्रशाखा संभवन्ति? तो शाखाभ्यः प्रशाखा संभवन्ति। एतासु प्रशाखासु एव पत्राणि पुष्पाणि फलानि च भवन्ति। एतासु प्रशाखासु
इन प्रशाखाओं में अणयोपदयो विशेषण पदम किम अस्ति, अणयोपदयो विशेषण पदम एतासु, विशेष पदम किम अस्ति प्रशाखासु, पत्राणि पुष्पाणि फलानि च भवन्ति। अस्मिन् वाक्ये कर्तृपदम किम अस्ति, पत्राणि पुष्पाणि फलानि च। जो काम करे, जो डोमिनेंट वर्ड है वो करता है, तो इस वाक्य में कर्तृपद कौन है, तो पत्राणि पुष्पाणि फलानि च। अस्मिन् वाक्ये क्रियापदम किम अस्ति, तो भवन्ति। नाउ मीनिंग, वृक्षा अस्माकं जीवनस्य आधारः सन्ति। वृक्ष हमारे जीवन का आधार है। ट्रीज आर द बेस ऑफ आवर लाइफ, मीन्स आवर लाइफ रेस्ट ऑन ट्री। एते भूमे उद्भवन्ति। एते ये वृक्ष, ये जो वृक्ष हैं वो भूमि से उत्पन्न होते हैं, भूमि से उत्पन्न होते हैं। दीज ट्रीज कम आउट फ्रॉम लैंड। एतेषां मूलानि पृथिव्यां दूरं दूरं ततानि भवन्ति। इनकी जड़ें, एतेषां इनकी जड़ें, मूलानि पृथ्वी पर दूर दूर तक फैले हुए होते हैं। देयर रूट्स आर स्प्रेड इन सॉइल इन लेंथ। मूलानाम उपरिष्टात् वृक्षस्य प्रकांडा भवति। जड़ों के ऊपर वृक्ष के तना होते हैं। प्रकांड मतलब तना होते हैं। जड़ों के ऊपर वृक्ष के तना होते हैं। देयर इज ए थिक स्टेम ऑफ ट्री अबव द रूट्स। प्रकांडात शाखा उद्भवन्ति। प्रकांडात बालकात, तना से शाखा उत्पन्न होते हैं। ब्रांचेज कम आउट फ्रॉम द स्टेम। शाखाभ्यः प्रशाखा संभवन्ति। और शाखाभ्यः शाखाओं से, चतुर्थी विभक्ति, शाखाओं से प्रशाखा, छोटी डालियाँ, दैट इज ट्विग्स, संभवन्ति उत्पन्न होते हैं। मतलब शाखाओं से टहनियाँ उत्पन्न होते हैं, टहनियाँ निकलते हैं। ट्विग्स, स्मॉल ब्रांचेज कम आउट फ्रॉम बिग ब्रांचेज। एतासु प्रशाखासु एव पत्राणि पुष्पाणि फलानि च भवन्ति। इन प्रशाखाओं में, इन टहनियों में ही पत्राणि पुष्पाणि फलानि च भवन्ति, पत्ते, फूल और फल होते हैं। लीव्स, फ्लावर्स, फ्रूट्स thrive in these twigs. So I think you have understood. Now you will write meaning either in Hindi or English. Thank you for listening.